गणाधिपति देवताभ्यो नमः अलांग पूजनं च करिष्ये ओम श्री गणपतये नमः ओम गणेशाय नमः पादौ पूजयामि ओम एकदन्ताय नमः दुर्गौ पूजयामि ओम पूर्वकर्णाय नमः जाह्नवी पूजयामि ओम विघ्नराजाय नमः दिग्गे पूजयामि ओम खगवहाय नमः वरुण पूजयामि ओम हेरंबाय नमः उदरं पूजयामि ओम लंबोदराय नमः उदरं पूजयामि गणानादाय नमः नाभि पूजयामि हेरंबाय नमः कटिं पूजयामि गणेशाय नमः हृदयं पूजयामि स्थूलकण्ठाय नमः कण्ठं पूजयामि स्कन्धाग्रजाय नमः स्कन्धौ पूजयामि पाशहस्ताय नमः हस्तौ पूजयामि गजवक्त्राय नमः वक्त्रं पूजयामि ఆకు ఇంకా ఉందిగా ఇంకా ఉందా సంచిలో ఏమున్నట్టు మీకు బొమ్మ ఎన్నో మామిడి ఆకులు ఉన్నట్టున్నాయి ఓం శూర్పకర్ణాయ నమః కర్ణం పూజయామి బాలచంద్రాయ నమః లలాటం పూజయామి విఘ్నరాజాయ నమः సర్వాంగాని పూజయామి ఓం శ్రీ గణాధిపతి దేవతాభ్యో నమః ఓం శ్రీ గణాధిపతి దేవతాభ్యో నమః ओम श्री गणाधिपति देवताभ्यो नमः ओम सुमुखाय नमः माचिपत्रं पूजयामि गणाधिपाय नमः दूर्वैघ्नं पूजयामि ओम हरधुनवे नमः दुतरपत्रं पूजयामि लंबोदराय नमः बद्रीपत्रं पूजयामि गुहाग्रजाय नमः अवामार्गपत्रं पूजयामि गजकर्णाय नमः तुलसीपत्रं पूजयामि एकदन्ताय नमः सूतपत्रं पूजयामि विकटाय नमः करवीरपत्रं पूजयामि ओम ओम एकदन्ताय नमः करवीरपत्रं पूजयामि भिन्नदन्ताय नमः विष्णुक्रान्तपत्रं पूजयामि सुवटवे नमः दार्विपत्रं पूजयामि सर्वेश्वराय नमः सिन्धुवारपत्रं पूजयामि सूर्पकर्णाय नमः ध्याजपत्रं पूजयामि सुराग्रजाय नमः गण्डलीपत्रं पूजयामि ओम योगवक्ताय नमः शमीपत्रं पूजयामि विनायकाय नमः अश्वत्थपत्रं पूजयामि सुरसेविताय नमः अर्जुनपत्रं पूजयामि कपिलाय नमः अर्कपत्रं पूजयामि ओम विघ्नेश्वराय नमः एकविंशतिपत्रं पूजयामि ओम श्री गणाधिपति देवताभ्यो नमः पूजानन्तरेण अष्टोत्तर शतनामावली पूजनं च करिष्ये ओम गजाय नमः ओम गणाध्यक्षाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः दैवमातृकाय नमः द्युकाय नमः प्रमुखाय नमः सुमुखाय नमः कृतिने नमः सुप्रदीप्ताय नमः ओम कपणते नमः ओम सुराध्यक्षाय नमः सुरारिज्ञाय नमः महागणपतये नमः महाज्ञाय नमः महाकालाय नमः महाबलाय नमः हेरम्बाय नमः लंबजटाय नमः हस्तकेवाय नमः महोदराय नमः मदोत्कटाय नमः महावीराय नमः मंत्रिणे नमः मंगलसुस्वराय नमः प्रमदाय नमः प्रथमाय नमः प्राज्ञाय नमः प्रमोदाय नमः मोदकप्रियाय नमः विघ्नकर्ते नमः विज्ञात्रे नमः विश्वनेत्रे नमः विराट्पतये नमः श्रीपतये नमः वाक्पतये नमः शृंगारिणे नमः आश्रितवत्सलाय नमः शिवप्रियाय नमः श्रीकृतकारिणे नमः शाश्विताय नमः कुमारगुरुवे नमः बालान्नाथाय नमः कुञ्जराकुलवन्द्याय नमः बलोदात्ताय नमः कान्तिपते नमः भक्तनिधे नमः श्रुतिमते नमः ओम भावगम्याय नमः कामिने नमः भवात्मजाय नमः कपिलवरदप्रियाय नमः पुराणाय नमः ब्रह्मचारिणे नमः पुष्टे नमः ब्रह्मरूपिणे नमः पुष्पलोक्षुप्ताय नमः ब्रह्मविद्याय नमः अग्रगण्याय नमः विष्णवे नमः अग्रपूज्याय नमः विष्णुप्रियाय नमः अग्रगामिने नमः भक्तजीविताय नमः मंत्रप्रदे नमः जितमन्मदाय नमः ध्यामीकरप्रदयाय नमः ऐश्वर्यकारणाय नमः सर्वाय नमः ध्यायते नमः सर्वोपास्याय नमः यक्षकिन्नरसेविताय नमः सर्वकर्ते नमः ओम गंगासुताय नमः सर्वनेत्राय नमः गणाधीशाय नमः सर्वसिद्धिप्रदायकाय